আগে জয় জগন্নাথ। हरी बोला, हरी हरी बोला, हरी हरी बोला। हरी बोला, हरी हरी बोला, हरी हरी बोला। त्रिनाथं जगतामधीशं चिदं स्वरूपं शरणैकनाथं श्रीनीलगोत्राधिपतिवरेण्यं सुरेन्द्रवन्द्यं प्रणतोऽस्मि नित्यम्। ओम श्री परमात्मने नमः। तो पंचदशोऽध्यायः श्री पुरुषोत्तम योग श्री भगवानुवाच ऊर्ध्वमूलमधस्ताखमस्मत्थं ब्रह्मणत्रयम् तन्नांसि यस्य परिणानि यस्तं वेद स वेदवित् अधश्च ऊर्ध्वं प्रसुतास्तस्य शाखा धामनं तत्परिमागितं तस्मिन् कथानानि पश्येयुः हरी बोला, हरी हरी बोला, हरी हरी बोला। गृहेद्वैतानि सञ्जाते वायुगन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं ध्यानमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तस्थितं मापे भुञ्जानं मा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः तन्धर्मनवस्थितं चक्नो प्राकृतस्थानो नैयपश्यन्ति चेतसः तदादित्वं गतं तेजो जगद्भासयतेऽखिलं गच्छन् रामसि यच्चाग्नो तत्तेजो विद्यवामगम् रामाविश्व च भूतानि धारयामि हमोजसा पुष्णामि चौषधिः सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां निहमास्थितः प्राणप्राणस्तमाज सर्वश्च चाहं